श्रीगणेशाय नमः। इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तजं भक्ताध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं योगानुक्रमणेन च शुक्लतेजःस्वरूपं च सत्ये सत्यस्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्टश्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दप्रभुनन्दनप्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलिशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचित् कुत्रचिन्निर्जनेरण्ये राधावक्षःस्थितस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिकाकबरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचित्राधिकापादे दन्तवन्तमलक्तकं राधार्चवती ताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचित्राधां पश्यन्तीं वक्रचक्षुषा दत्तवन्तं च राधायै कृत्वा मालां च कुत्रचित्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं तां विहाय च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचित् बालकैः सह कालीयमूर्ध्नि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचित् बालकैः सह स्तुत्वा शक्रहस्तवेन्द्रेण प्रणनाम हरिं धिया पुरा दत्तेन गुरुणा रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्कुमाराय पुष्करे ब्रह्मणा पुरा
तेन चाङ्गीरसे दत्तं गुरुवेङ्गिरसा मुने। इन्द्रमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् इह प्राप्य दृढां भक्तिं मन्ते दास्यं लभेत् ध्रुवम्। जन्ममृत्युजराव्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। इन्द्रकृतं श्रीकृष्णस्तोत्रं समाप्तं। श्रीकृष्णार्पणमस्तु।